नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। मिथ्यात्वस्य मिथ्यात्वं वा सत्यत्वं वा इति प्रश्ने कृते मिथ्यात्वस्यापि मिथ्यात्वमेव इत्युक्तम्। एकस्मिन् धर्मिणि प्रसक्तयोः विरुद्धयोर्धर्मयोः एकस्य मिथ्यात्वे अपरस्य अधिकसत्ताकत्वम् इति नियमस्तु सर्वत्र न भवति, किन्तु यत्र निषेध्यतावच्छेदकं भिन्न भिन्नं प्रत्येकवृत्ति भवेत्, भिन्नेन भिन्नेन धर्मेण यदा निषेधः क्रियते न तु एकेन धर्मेण निषेधः क्रियते, तत्रैव एकस्य मिथ्यात्वे अपरस्य सत्यत्वम् इति एकेनैव निषेध्यतावच्छेदकेन यदा उभयं निषिध्यते तदा तथा न भवति इति उक्तम्। तदेव उच्यते प्रकृते तु निषेध्यतावच्छेदकम् एकमेव दृश्यत्वादि, यथा गोत्वाश्वत्वयोः एकस्मिन् गजे निषेधे गजत्वात्यन्ताभावव्याप्यत्वं निषेध्यतावच्छेदकम् उभयोस्तुल्यम् इति न एकतर निषेधे अन्यतरसत्वं तद्वत्। यथा च इदानीं इदं प्रष्टव्यं, सत्यत्वं मिथ्यात्वम् अनयोः परस्परविरहरूपवत्वं रूपत्वं वा परस्परविरहव्यापकत्वं वा परस्परविरहव्याप्यत्वं वा इति। यतोहि परस्परविरहरूपत्वं चेत् एवं निषेद्धुं न शक्यते। परस्परविरहरूपयोर्द्वयोः एकेन धर्मेण निषेधः कर्तुं न शक्यते। एकेन निषेध्यतावच्छेदकेन निषेधो न संभवति। परस्परविरहव्यापकयोरपि धर्मयोः एकेन निषेध्यतावच्छेदकेन निषेधः कर्तुं न शक्यते। तस्मात् परस्परविरहव्याप्यत्वं वक्तव्यं। गोत्वाश्वत्वयोः परस्परविरहव्याप्यत्वम् अस्ति, तस्मात् गजत्वात्यन्ताभावव्याप्यत्वेन रूपेण एकेन धर्मेण उभयोरपि निषेधः गजे संभवति। गजे गोत्वं नास्ति, अश्वत्वं च नास्ति। गजत्वात्यन्ताभावव्याप्यत्वम् उभयसाधारणम् एकं निषेध्यतावच्छेदकम् इदमपि उक्तम्। तद्वत् गोत्वाश्वत्वयोः यथा परस्परविरहरूपत्वं वा परस्परविरहव्यापकत्वं वा नास्ति, किन्तु परस्परविरहव्याप्यत्वमेव, तथा सत्यत्वमिथ्यात्वयोरपि तथैव स्थितिर्वा इति प्रष्टव्यम्। इति चेत् तथैव इति समाधानम् उच्यते। यथा च सत्यत्वमिथ्यात्वयोर्न परस्परविरहरूपत्वं न वा परस्परविरहव्यापकत्वं तथा उपपादितम् अधस्तात्। अयं विषयः अधस्तात् पूर्वमेव उपपादितः। उपपादितो वा? न उपपादितः। प्रथममिथ्यात्वलक्षणप्रकरणे किम् उपपादितं? सत्त्वासत्त्वयोः परस्परविरहरूपत्वं वा परस्परविरहव्यापकत्वं वा नास्ति, किन्तु परस्परविरहव्याप्यत्वमेव इति उक्तम्। सत्यत्व मिथ्यात्वयोः न विषये एवं नोक्तम्, सत्व असत्वयोर्विषये उक्तम्।
मिथ्यात्वं नाम असत्वं नास्ति। तर्हि सत्यत्वं मिथ्यात्वयोर्विषयेपि परस्परविरहव्याप्यत्वमेव इति कुत्र उक्तम् इत्युक्ते कुत्रापि नोक्तं। तर्हि कथम् अधस्ताद् उपपादितम् इत्युच्यते इति चेत् पश्यन्तु कथं पङ्क्तिरस्ति। तथा उपपादितमधस्ताद् इत्यस्ति। तदुपपादितमधस्ताद् इति नोक्तं। तथा उपपादितम् इदमपि यथा सिद्ध्येत् तथा उपपादितम् इत्युक्ते सत्यत्व असत्यत्वे आदाय सत्त्वासत्त्वे आदाय यो विषयः निरूपितः तत्र निरूपणयुक्तिस्तु सत्यत्व मिथ्यात्वयोरपि तुल्या इति कृत्वा यद्यपि इदं न उपपादितं परन्तु एतदपि उपपादयितुम् अपेक्षिता युक्तिस्तु उपपादिता। तस्मात् तथा उपपादितम् इति लिखितम्। इतः परं परस्परविरहरूपत्वेपि विषमसत्ताकयोरविरोधात् इति। विरोधो न भवति वा इति पृष्टे न भवति। परस्परविरहरूपत्वम् इति स्वीक्रियते। वस्तुगत्या नास्ति इत्युक्तं। परस्परविरहरूपत्वं नास्ति इत्युक्तं नाम परस्परविरहरूपत्वं यथा न भवति तथा युक्तिरुपपादिता सत्त्वासत्त्वे आदाय। सत्यत्वमिथ्यात्वयोरपि एवमेव वा? सत्यत्वमिथ्यात्वयोः परस्परविरहरूपत्वं न भवति वा इत्युक्ते परस्परविरहरूपत्वं न भवति। यद्यपि द्वितीयमिथ्यात्वलक्षणस्य अन्ते ब्रह्मणि सत्यत्वं नाम मिथ्यात्वाभाव एव अधिकरणात्मकः इति लिखितं। सत्यत्वं नाम कश्चिदन्यो भावधर्मः इति न, मिथ्यात्वाभाव एव सत्यत्वम् इति एवं रूपेण लिखितमस्ति। एवञ्च सत्यत्वं मिथ्यात्वाभावः, ब्रह्मणि सत्यत्वं मिथ्यात्वाभावः। प्रपञ्चे मिथ्यात्वं सत्यत्वाभावो वा? तथा नोक्तं। प्रपञ्चे मिथ्यात्वं नाम सत्यत्वाभावः इति नोक्तं खलु। तस्मात् परस्परविरहरूपत्वं तु नास्ति एव। पूर्वपक्षिणां मतम् आदाय कृत्वा चिन्तया तथा स्वीकारेऽपि तुष्यतुर्जनन्यायेन परस्परविरहरूपत्वस्वीकारेऽपि दोषः नास्ति इति उच्यते। परस्परविरहरूपत्वेऽपि विषमसत्ताकयोरविरोधात् इति। विषमसत्ताकत्वं यदा उच्यते तदा परस्परविरहरूपयोरपि द्वयोः एकत्र सामानाधिकरण्यं सम्भवति। यथा शुक्तौ प्रातिभासिकं रूप्यमप्यस्ति, व्यावहारिकः रूप्याभावश्च अस्ति, समानाधिकरणः, विरोधं विनैव तिष्ठति। तस्मात् विषमसत्ताकत्वं यदि भवति तर्हि परस्परविरहरूपत्वेपि क्षतिर्नास्त्येव इति उच्यते। कथं विषमसत्ताकत्वम् इत्युक्ते तद् वक्तव्यं। व्यावहारिकमिथ्यात्वेन व्यावहारिकसत्यत्वापहारेऽपि काल्पनिकसत्यत्वानपहारात्। व्यावहारिकमिथ्यात्वेन व्यावहारिकसत्यत्वापहारेऽपि काल्पनिकसत्यत्वानपहारात् इति। कुत्र इमां पङ्क्तिं दृष्ट्वा किं प्रतीयते? प्रपञ्चस्य काल्पनिकसत्यत्वे विरोधो नास्ति इति उच्यते वा? तथा न। प्रपञ्चस्य काल्पनिकसत्यत्वं न, प्रपञ्चस्य व्यावहारिकसत्यत्वमेव वक्तव्यं। किं तर्हि उच्यते? प्रपञ्चसत्यत्वस्य का सत्ता इति उच्यते। इदं द्वितीयमिथ्यात्वलक्षणविचारेपि प्रसङ्गात् आगतं। प्रपञ्चः व्यावहारिकः, परन्तु प्रपञ्चस्य सत्यत्वं प्रातिभासिकम्। इत्युक्ते प्रपञ्चे व्यावहारिकसत्ता अस्ति। व्यावहारिकसत्ता नाम कश्चन सखण्डधर्मः, एवं खलु? व्यावहारिकसत्ता नाम काचन जातिर्न, व्यावहारिकसत्ता इति कश्चन सखण्डधर्मः। ब्रह्मप्रमा अतिरिक्त अबाध्यत्वम् इति उच्यतां। किमपि व्यावहारिकत्वं न वक्तव्यम्। इदं च व्यावहारिकत्वं प्रपञ्चे व्यावहारिकत्वम् अस्ति। प्रपञ्चसत्यत्वे
व्यावहारिकत्वं नास्ति, प्रपञ्चसत्यत्वे प्रातिभासिकत्वमेव। प्रपञ्चसत्यत्वं प्रपञ्चे विद्यमानं सत्यत्वं व्यावहारिकं न। प्रपञ्चो व्यावहारिकः, प्रपञ्चे विद्यमानं सत्यत्वम् इति धर्मः प्रातिभासिकसत्ताकः। प्रपञ्चसत्यत्वे व्यावहारिकसत्ता नास्ति, किन्तु प्रातिभासिकसत्ता एव वर्तते इति निश्चयं कुर्मः। इदानीं पश्यतु, मिथ्यात्वे व्यावहारिकसत्ता अस्ति, सत्यत्वे प्रातिभासिकसत्ता अस्ति, तस्मात् तयोः विरोधो नास्ति इति उच्यते। मिथ्यात्वस्य सत्ता व्यावहारिकसत्ता, सत्यत्वस्य सत्ता प्रातिभासिकसत्ता इति। कथम् एवम् उच्यते? प्रपञ्चसत्यत्वे प्रातिभासिकसत्ता अस्ति इति कथम् उच्यते इत्युक्ते, प्रातिभासिकसत्तायाः लक्षणं तत्र आगच्छति। किं नाम प्रातिभासिकत्वम् इति पृष्टे, ब्रह्म प्रमा अतिरिक्त बाध्यत्वं प्रातिभासिकत्वं। शुक्तिरूप्यादौ ब्रह्म प्रमा अतिरिक्तया शुक्तिप्रमया बाध्यत्वात् शुक्तिरूप्यं प्रातिभासिकमित्युच्यते। तद्वत् प्रपञ्चसत्यत्वं बाधितुं ब्रह्मज्ञानस्य अपेक्षा नास्ति, किन्तु ब्रह्मज्ञान अन्येन मिथ्यात्वज्ञानेनापि मिथ्यात्वनिश्चयेनापि प्रपञ्चो मिथ्या इत्याकारक अनाहार्य अप्रामाण्य अनास्कन्दित निश्चयेन किं बाध्यते? प्रपञ्चसत्यः इति बुद्धिः भ्रम एव इति निश्चीयते। भ्रमनिश्चायकत्वमेव बाधकत्वं, भ्रमत्वनिश्चायकत्वम्। एवञ्च प्रपञ्चसत्यत्वं बाधितुं ब्रह्मज्ञानस्य अपेक्षा नास्ति, प्रपञ्चं बाधितुं ब्रह्मज्ञानस्य अपेक्षा वर्तते इति कृत्वा प्रपञ्चस्य ब्रह्मज्ञान अन्यप्रमया ब्रह्मप्रमा अतिरिक्तप्रमया प्रपञ्चस्य बाध्यत्वं नास्ति, परन्तु प्रपञ्चसत्यत्वं बाध्यते इति कृत्वा ब्रह्मप्रमा अतिरिक्त बाध्यत्वस्यैव सत्वात् प्रपञ्चसत्यत्वे प्रातिभासिकी सत्ता, मिथ्यात्वे तु व्यावहारिकी सत्ता। यतोहि प्रपञ्चो मिथ्या इति व्यवहारः ब्रह्मज्ञानपर्यन्तम् अनुवर्तते, प्रपञ्चसत्य इति व्यवहारः ब्रह्मज्ञानपर्यन्तं नानुवर्तते। यदा श्रुतिजन्यविवेको जायते तदा सत्यत्वबुद्धिरप्रमैव इति निश्चयो भवति इत्याशयः। तदेव उक्तं, व्यावहारिकेण मिथ्यात्वेन प्रपञ्चमिथ्यात्वेन व्यावहारिकसत्यत्वापहारेपि इत्युक्ते प्रपञ्चसत्यत्वे व्यावहारिकत्वापहारेपि व्यावहारिकत्वस्य निष्कासनं भवति, अपहारो भवति। तथापि काल्पनिकत्वानपहारात् प्रातिभासिकत्वानपहारात् इति। एवञ्च विषमसत्ताकत्वात् विरोधो नास्ति इति समर्थितम्। तार्किकमतसिद्धसंयोगतदभाववत् सत्यत्वमिथ्यात्वयोः समुच्चयाभ्युपगमाच्च इति। इदं प्रकारान्तरेण समाधानम्। सत्यत्वमिथ्यात्वयोः कथं समुच्चयः परस्परविरुद्धयोः इति किल वयम् इदानीं चिन्तयामः। एकं समाधानम् उक्तं, सत्यत्वं प्रातिभासिकं, मिथ्यात्वं व्यावहारिकं, तस्मात् तयोः सामानाधिकरण्ये दोषो नास्ति। इदानीं प्रकारान्तरेण समाधानं, तार्किकमतसिद्धसंयोगतदभाववत् सत्यत्वमिथ्यात्वयोः समुच्चयाभ्युपगमाच्च इति। दृष्टान्तस्तु प्रसिद्धः। तार्किकमते संयोगतदभावयोः एकाधिकरणवृत्तित्वम् अङ्गीकृतमस्ति, तद्वदेव सत्यत्वमिथ्यात्वयोरपि समुच्चयः भवतु इति। एवम् उच्यमाने झटिति प्रश्नो भवति, तथा चेत् सत्यत्वमिथ्यात्वयोः अव्याप्यवृत्तित्वं स्यात्, सत्यत्वमपि अव्याप्यवृत्ति, मिथ्यात्वमपि अव्याप्यवृत्तिः इति स्यात्, अव्याप्यवृत्ति इति स्यात्। यतोहि तार्किकैः किमर्थं, तार्किकैः कुतः संयोगस्य तदभावस्य च एकत्र वृत्तित्वम् उपेयते इत्युक्ते द्वयोरपि अव्याप्यवृत्तित्वात्।
संयोगाभावोऽपि अव्याप्यवृत्तिः संयोगोऽपि अव्याप्यवृत्तिः तद्दृष्टान्तेन इदम् उच्यते चेत् अनयोरपि अव्याप्यवृत्तित्वमेव स्यात् खलु इति तस्य समाधानं सिद्धिकारैर्नोक्तं किं समाधानं वक्तव्यम् इत्युक्ते मानाभावादित्येव किं मानाभावादित्युक्ते संयोगतदभावयोः द्वयोरपि अव्याप्यवृत्तित्वम् उक्त्वैव सामानाधिकरण्यं निर्वोढव्यम् इति तार्किकैः कुतः निर्णीतं प्रतीतिबलात् निर्णीतम् इति वक्तव्यं संयोगोऽपि प्रतीयमानः किञ्चिदवच्छेदेनैव प्रतीयते संयोगाभावोऽपि प्रतीयमानः किञ्चिदवच्छेदेनैव प्रतीयते एकावच्छेदेन च विरोधो लभ्यते यदवच्छेदेन संयोगस्तदवच्छेदेन तदभावो न प्रतीयते तस्मात् तयोः अव्याप्यवृत्तित्वम् आदायैव सामानाधिकरण्यं व्यवहृतं तार्किकैः तद्दृष्टान्तेन इदम् उच्यते चेदपि कस्मिन् अंशे दृष्टान्तः एकत्र सामानाधिकरण्यं भवति इत्यत्र दृष्टान्तः परन्तु अव्याप्यवृत्तित्वम् आयाति इति न वक्तुं शक्यते कुतः व्याप्यवृत्तित्वे विरोधाभावात् यतोहि प्रपञ्चस्य सत्यत्वं प्रपञ्चस्य मिथ्यात्वम् इति धर्मद्वयं तत्र सत्यत्वग्राहकं प्रमाणं यत्किमपि भवतु प्रत्यक्षं वा अनुमानं वा यत्किञ्चित् प्रमाणं भवतां कृते प्रपञ्चे सत्यत्वं ग्राहयति इति चिन्तयतु इदं प्रमाणं यत् प्रमाणं भवतः कृते सत्यत्वं ग्राहयति तत् किं प्रपञ्चे अव्याप्यवृत्तिसत्यत्वं ग्राहयति वा न सत्यत्वं व्याप्यवृत्तित्वेन ग्राहयति प्रत्यक्षप्रमाणं प्रपञ्चे व्याप्यवृत्तिसत्यत्वं ग्राहयति मिथ्यात्वं कः ग्राहयति श्रुतिः वेदान्तः मिथ्यात्वं ग्राहयति वेदान्तवाक्यं नेहनानास्ति किञ्चन इति नेहनानास्ति किञ्चन इति वाक्यमपि किम् अव्याप्यवृत्तिमिथ्यात्वं ग्राहयति वा न व्याप्यवृत्ति एव मिथ्यात्वं ग्राहयति एवञ्च येन प्रमाणेन अथवा याभ्यां प्रमाणाभ्यां प्रपञ्चे सत्यत्वं मिथ्यात्वं च गृह्यते ताभ्यां प्रमाणाभ्यां तौ धर्मौ व्याप्यवृत्तित्वेनैव गृह्यते तस्मात् कपिसंयोगतद्भावयोरिव इव अव्याप्यवृत्तित्वं स्यात् इति तु आपादयितुं न शक्यते विरोधाभावात् संयोगतद्भावयोः व्याप्यवृत्तित्वे विरोधो वर्तते प्रत्यक्षप्रतीतिरेव विरुद्धा भवति अत्र तु विरोधो नास्ति तावदेव तस्मात् अविरोधेनैव समुच्चयः अभ्युपगम्यते इति विरोधो नास्ति चेत् कथं पृच्छति तावदेव इतः परम् एकस्य साधकेन अपरस्य बाध्यत्वं विषमसत्ताकत्वे प्रयोजकम् इति लिखति एकस्य साधकेन अपरस्य बाध्यत्वं विषमसत्ताकत्वे प्रयोजकम् इदं किमर्थं लिख्यते इति वक्तव्यं खलु केन पृष्टम् इदानीं विषमसत्ताकत्वे किं प्रयोजकम् इति किमर्थं लिख्यते इति चेत् विषमसत्ताकत्वे किञ्चित् प्रयोजकं पूर्वं निरूपितं तत् न सम्यक् एकस्मिन् धर्मिणि प्रसक्तयोः तत्र गन्तव्यं पुनः विचारे एकस्मिन् धर्मिणि प्रसक्तयोर्द्वयोर्धर्मयोर्मध्ये एकस्य निषेधे अपरस्य सत्यत्वम् इति तत्रैव भवति यत्र भिन्नाभ्यां निषेध्यतावच्छेदकाभ्यां निषेधः क्रियते निषेध्यतावच्छेदकधर्मद्वयमादाय प्रत्येकं प्रत्येकं यदा निषिध्यते तदा भवति इत्युक्तम् परन्तु तदपि सम्यक् वा इत्यालोचनीयम् भिन्न भिन्न धर्माभ्यां निषेधे कृते एकस्य निषेधे सति अपरस्य अधिकसत्ताकत्वं भवति वा कथम् एवं वक्तुं शक्यते कुत्रचित् तथा दृष्टं सर्वत्र तथा दृष्टम् इति वक्तुं न शक्यते यतः गोत्वम् अश्वत्वं च स्वीक्रियताम् गोत्वम् अश्वत्वम् इत्येतद्वयं गजे प्रसक्तम्
इदानीं द्वयोरपि निषेधः क्रियते एकेन निषेध्यतावच्छेदकेन इति पूर्वं वर्णितं। किं तत् निषेध्यतावच्छेदकं? गजत्वात्यन्ताभावव्याप्यत्वं। गजत्वात्यन्ताभावव्याप्यत्वं। गजत्वात्यन्ताभावव्याप्यत्वं गोत्वेप्यस्ति अश्वत्वेप्यस्ति। यत्र यत्र गोत्वं तत्र तत्र गजत्वात्यन्ताभावः, यत्र अश्वत्वं तत्रापि गजत्वात्यन्ताभावः इत्येवं रीत्या गजत्वात्यन्ताभावव्याप्यत्वम् इत्ययं धर्मः कुत्र अस्ति? गोत्वे च अस्ति, अश्वत्वे च अस्ति। सम्यक् इति कृत्वा अनेन एकेन धर्मेण निषेधः क्रियते यदा, तदा उभयोरपि निषेधः कृतो भवति इति सम्यक्, तत्र कोऽपि क्लेशो नास्ति। परन्तु एतावता गजे गोत्वस्य निषेधे कर्तव्ये अनेनैव धर्मेण निषेधः कर्तव्यः इति कोऽपि नियमोऽस्ति वा? गोत्वं गोत्वत्वेन निषिध्यते इति न सम्भवति वा? किं गजे गोत्वमस्ति वा? गजे गोत्वं नास्ति, गोत्वत्वेन रूपेण निषेधः। अश्वत्वं कथं निषिध्यते? अश्वत्वत्वेन निषेधः। एवं निषेधो न कर्तव्यः इति अस्ति वा? तदपि कर्तुं शक्यते। एवञ्च गजत्वात्यन्ताभावव्याप्यत्वं रूपम् एकं धर्ममादायैव उभयोरेव निषेधः कर्तव्यः इति कोऽपि नियमो नास्ति। प्रत्येकवृत्तिधर्ममादाय प्रत्येकं निषेधोऽपि कर्तुं शक्यते एव। तथा चेत् किम् आयातं? यदा गोत्वत्वेन गोत्वं निषिध्यते इति मन्यतां, गजे गोत्वं नास्ति इति निषेधः। गोत्वं नास्ति इति निषेधस्य आकारः किमर्थम् उच्यते? गोत्वत्वेन निषेधः इति वक्तुं। नो चेत् गोत्वं नास्ति इति निषेधो न, गजत्वात्यन्ताभावव्याप्यं नास्ति इति निषेधः कर्तव्यः। गजत्वात्यन्ताभावव्याप्यत्वेन निषेधपक्षे तथा प्रतीते निषेधस्य आकारः तथा वक्तव्यः। गजे गजत्वात्यन्ताभावव्याप्यं नास्ति इति निषेधश्चेत् तत्र निषेध्यतावच्छेदकधर्मो भवति गजत्वात्यन्ताभावव्याप्यत्वम्। इदानीं गोत्वं नास्ति इति निषेधः क्रियते, न कर्तव्यं वा? कर्तुं शक्यते। तथा चेत् गोत्वत्वेन रूपेण गोत्वं निषिद्धं मन्यतां, गजे गोत्वत्वेन रूपेण गोत्वं नास्ति, गोत्वं नास्ति इति निषेधः कृतः। झटिति अश्वत्वं गोत्वापेक्षया अधिकसत्ताकं भवति वा? न भवति। भवता किमुक्तं? यदा भिन्नं भिन्नं धर्ममादाय निषेधः क्रियते तदा एकस्य निषेधे कृते अपरस्य अधिकसत्ताकत्वं भवति इति खलु उक्तं। तथा न दृश्यते इति शङ्का। तदा उच्यते मम तथा विवक्षा नास्ति इति आचार्येण उच्यते। मम तथा विवक्षा नास्ति इत्युक्ते भिन्नभिन्नधर्माभ्यां यदि निषेधः क्रियते तर्हि एकस्य निषेधे अपरस्य अधिकसत्ताकत्वं भवत्येव इति नियमो न। किन्तु किं मया उक्तम् इत्युक्ते एकस्य बाधकेन अपरस्य अधिकसत्ताकत्वं तत्रैव भवति यत्र भिन्नधर्माभ्यां निषेधः क्रियते। इत्युक्ते एकेन निषेधितावच्छेदकेन निषेधे कृते एकस्य निषेधे अपरस्य अधिकसत्ताकत्वं न भवति इत्यत्रैव मम तात्पर्यम्। भिन्नभिन्नधर्माभ्यां निषेधे कृते एकस्य निषेधे अपरस्य अधिकसत्ताकत्वं भवति इत्यत्र तात्पर्यं मम नास्त्येव। कदाचित् भवति, कदाचित् न भवति। तर्हि एकस्य निषेधे अपरस्य अधिकसत्ताकत्वं कदा भवति इति वक्तव्यं खलु। भिन्नधर्माभ्यां निषेध्यत्वं तत्र प्रयोजकं न इत्युक्तम्। एकस्य निषेधे अपरस्य अधिकसत्ताकत्वे किं प्रयोजकम् इति पृष्टे भिन्ननिषेध्यतावच्छेदकावच्छिन्नत्वम् इति एवं न तन्न प्रयोजकं। किं तर्हि प्रयोजकम् इति वक्तव्यं। तदुच्यते एकस्य साधकेन अपरस्य बाध्यत्वं विषमसत्ताकत्वे प्रयोजकम्। एकस्य साधकेन अपरं बाध्यते इति मन्यताम्। एकं साध्यते चेत् अपरं नष्टं भवति, अपरं साध्यते चेत् इदं नष्टं भवति इति ययोर्धर्मयोः स्वरूपं वर्तते, तयोः विषमसत्ताकत्वम् इति नियमः। इदमेव प्रयोजकं मया विवक्षितमस्ति। यथा किमुक्तम्? एकस्य साधकेन अपरस्य बाध्यत्वं विषमसत्ताकत्वे प्रयोजकं यथा शुक्तिरूप्य तदभावयोः। स्पष्टं? शुक्तिरूप्यस्य साधकं प्रमाणम् आनीतं चेत् रूप्याभावः न्यूनसत्ताको भवति। रूप्याभावस्य साधकं प्रमाणम् आनीतं चेत् रूप्यम् अधिकसत्ताकं न्यूनसत्ताकं भवति।
इत्युक्ते यत् प्रमाणेन सिद्धं तदन्यत् तदपेक्षया न्यूनसत्ताकं भवति इति। यथा शुक्तिरूप्य तदभावयोः विषमसत्ताकत्वम् अस्ति। एकबाधकबाध्यत्वं च समसत्ताकत्वे प्रयोजकम्। एकेन बाधकेन द्वयमपि बाध्यते चेत् तयोः समसत्ताकत्वम् इति नियमो भवति। यथा शुक्तिरूप्य शुक्तिभिन्नत्वयोः, शुक्तिरूप्यं शुक्तिभिन्नत्वम्, इयं शुक्ति तत्र भ्रमकाले इदं रजतम् इति भ्रमः, इदं रूप्यम् इति भ्रमः, इदं शुक्तिभिन्नम् इति च भ्रमो भवति खलु। यदा रूप्यं पश्यति रूप्यत्वेन रूपेण तद् दृश्यते तर्हि शुक्तिः इति ज्ञातुं शक्यते वा? तर्हि शुक्तिभिन्नम् इत्येव पश्यति। एवञ्च शुक्तिभिन्नत्वं रूप्यत्वं द्वयं तत्र पश्यति भ्रमकाले। इदं शुक्तिभिन्नं रूप्यं न तु शुक्तिः इति खलु भ्रमः। एवञ्च भ्रमकाले द्वयं प्रसक्तमस्ति, एकं रूप्यम् अपरं शुक्तिभिन्नत्वं। द्वयोरपि युगपन्निषेधः। इयं शुक्तिः नात्र रजतं नात्र रूप्यम् इति ज्ञानेन यदा निषेधो भवति तदा रूप्यं शुक्तिभिन्नत्वं द्वयमपि अपगतं भवति, द्वयोरपि प्रातिभासिकत्वम् आयाति। रूप्यमपि प्रातिभासिकं, शुक्तौ आरोपितं रूप्यमपि प्रातिभासिकं, शुक्तौ आरोपितं शुक्तिभिन्नत्वमपि प्रातिभासिकम् इति समसत्ताकत्वं लभ्यते। कुतः? एकेन बाधकज्ञानेन बाध्यत्वम् अस्ति। अतः एकबाधकबाध्यत्वं समसत्ताकत्वे प्रयोजकम्। यथा शुक्तिरूप्य शुक्तिभिन्नत्वयोः अस्ति च प्रपञ्च तन्मिथ्यात्वयोः एकबाधक एक ब्रह्मज्ञानबाध्यत्वम् इति। प्रपञ्चस्य प्रपञ्चोऽपि ब्रह्मज्ञानेनैव बाध्यते, प्रपञ्चमिथ्यात्वमपि ब्रह्मज्ञानेनैव बाध्यते इति कृत्वा प्रपञ्चस्य तन्मिथ्यात्वस्य च समसत्ताकत्वमस्ति, व्यावहारिकसत्ताकत्वमस्ति। प्रपञ्चसत्यत्वं तु न ब्रह्मज्ञानेनैव बाध्यते, किन्तु ब्रह्मज्ञान अतिरिक्तेन प्रपञ्चमिथ्यात्वनिश्चयेनापि प्रपञ्चसत्यत्वं बाध्यते। अतः प्रपञ्चसत्यत्वस्य व्यावहारिकसत्ता नास्ति। अस्ति च प्रपञ्च तन्मिथ्यात्वयोः एकब्रह्मज्ञानबाध्यत्वम्। अतः समसत्ताकत्वात् मिथ्यात्वबाधकेन प्रपञ्चस्यापि बाधात् न अद्वैतक्षतिरिति कृतमधिकेन। अतः समसत्ताकत्वात् मिथ्यात्वबाधकेन प्रपञ्चस्यापि बाधात्, मिथ्यात्वबाधकं यद् ब्रह्मज्ञानं तत् किं करोति? प्रपञ्चं सत्यं व्यवस्थापयति इति न, प्रपञ्चमपि बाधते। तस्मात् अद्वैतक्षतिर्नास्ति इति कृतमधिकेन इत्युक्तम्। अलं विस्तरेण इत्यर्थः। अत्र अलं विस्तरेण इत्यस्य किञ्चित् व्याख्यानं कृतं ब्रह्मानन्दीय, बहुदूरं व्याख्यानं कृतम्। अलं विस्तरेण अलम् इत्युक्ते तत्र वस्तुगत्या किञ्चित् इतोपि वक्तुं शक्यम्, अत्र मास्तु इति खलु आशयः प्रतीयते। यद्यपि इतोपि कश्चन विस्तरः विशेषांशाः केचन वक्तव्याः वर्तन्ते, इदानीं मास्तु इत्येवं रूपेण आचार्यः उपरतः इति प्रतीयते कृतमधिकेन इत्यनेन। तर्हि किम् इतः परम् एतैः विवक्षितं स्यात् इति अनेके अंशाः ब्रह्मानन्दीये उक्ताः। एकम् अंशम् उक्त्वा इदं प्रकरणं समापयामि। किमस्ति? वस्तुगत्या एवं प्रश्न एव न कर्तव्यः। मिथ्यात्वं मिथ्या न वा इति इदं चोद्यं भवति खलु। इदं निग्रहस्थानं जातिः इत्युच्यते। असदुत्तरं जातिः इति अस्ति। असदुत्तरं जातिः निग्रहस्थानेषु अन्तर्गतम्। असदुत्तरम् इत्युक्ते उत्तरं न, चोद्यमेव। उत्तरशब्देन तत्र चोद्यमेव उच्यते। यादृशं चोद्यं न प्रष्टव्यम् इत्युक्ते मिथ्यात्वं मिथ्या न वा इति खलु चोद्यं पृष्टम्। एतत् चोद्यं पृष्ट्वा अस्य उत्तरम् अद्वैती न वदेत्, तदानीम् अद्वैतिनः पराजयो भवति इति मत्वा खलु प्रतिपक्षी इदं चोद्यं करोति। परन्तु अस्माभिः चोद्यं यदा क्रियते तदा बहु आलोचनीयं। समानं चोद्यं मम उपरि अपि भवेत् तर्हि मयापि तस्य उत्तरं वक्तव्यं भवेत्
तदुत्तरं यदि मम सकाशेऽपि न भवति तर्हि तादृशं चोद्यं प्रतिपक्षिणां सकाशेऽपि न प्रष्टव्यम् इति मर्यादा अस्ति वादे। यदि इमां मर्यादाम् उल्लङ्घ्य चोद्यं करोति तर्हि जातिः असदुत्तरं जातिः इति निग्रहस्थानं भवति इति। अत्र किमस्ति, प्रपञ्चो मिथ्या इति उच्यते, मिथ्यात्वं मिथ्या न वा इति पृष्ट्वा तेन कोलाहलः कृतः। तुल्यरीत्या मयापि भवत्सकाशेऽपि प्रष्टुं शक्यते। शुक्तिरूप्यम् असत् इति उच्यते खलु भवता, असत्वम् असद्वा सद्वा, असत्वम् असति यद् असत्वं तद् असद्वा सद्वा इति पृष्टे इयमेव स्थितिः। कथम्, असत्वं यदि असत् तर्हि असतः सत्वं स्यात्, असत्वस्य असत्वे असतः सत्वं स्यात्, असत्वस्य सत्वे असति सदसतोः सम्बन्धाभावात् असति असत्वं न तिष्ठेत्। असति विद्यमानो धर्मः खलु असत्वम्, असत्वं यदि सत् स्यात् तर्हि असति कथं सत् तिष्ठति, तर्हि असत्वम् असति असत्वमपि असत् इति वक्तव्यम्। असत्वम् असत् चेत् असत् सत् स्यात् इति पृष्टे उत्तरं नास्ति। तस्मात् एतादृशप्रश्नकरणेन प्रतिवादी जेतुं न शक्यते इत्येवम् इतोपि अनेके अंशाः तत्र विचारिताः। इदानीम् एतावत् पर्याप्तम्। एवञ्च एतावता साध्यत्वेन निवेशयितुं योग्यानां मिथ्यात्वलक्षणानां निरूपणं कृत्वा तदनन्तरं मिथ्यात्वस्य मिथ्यात्वं वा सत्यत्वं वा इति विचारं कृत्वा इतः परं हेतुविचारः आरभ्यते। विमतं मिथ्या दृश्यत्वात् जडत्वात् परिच्छिन्नत्वात् इत्येवं प्राचां प्रयोगाः वर्तन्ते इत्युक्तम्। तत्र एकैको हेतुः मिथ्यात्वसाधनाय उपयुक्तानां हेतूनां निरूपणम् इदानीम् इतः परं कर्तव्यमस्ति। तत्र आदौ दृश्यत्वहेतुः निरूप्यते। प्रपञ्चः मिथ्या दृश्यत्वात् इत्युक्ते कोऽर्थः, दृश्यत्वं दृश्यते इति कृत्वा मिथ्या इति कथनस्य आशयकः अभिप्रायकः इति तु निरूपणीयम्। तत् अस्य सिद्धान्तग्रन्थः यदा आरभ्यते तदानीं निरूपयिष्यामि। इदानीं ग्रन्थं पठित्वा पूर्वपक्षिणां मुखात् प्रश्नान् शृणुमः, अनन्तरं समाधानग्रन्थे सर्वं वक्ष्यामः। ननु मिथ्यात्वे साध्ये हेतुकृतं यद् दृश्यत्वं तदप्युपपादनीयम्, अवश्यम् उपपादनीयम्। तथा हि किमिदं दृश्यत्वं, दृश्यत्वं नाम किं प्रश्नः क्रियते। वृत्तिव्याप्यत्वं वा फलव्याप्यत्वं वा साधारणं वा कदाचित् कथञ्चित् चिद्विषयत्वं वा स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा नियतिर्वा अस्वप्रकाशत्वं वा इति षोढा विकल्पः क्रियते। अत्र दृश्यत्वम् इत्यनेन यथाश्रुत लोकप्रसिद्धार्थो न विवक्षितः इति पूर्वपक्षी अपि जानाति। दृश्यत्वम् इति लोकप्रसिद्धार्थकः चक्षुरिन्द्रियेण यद् दृश्यते तत् दृश्यं, तत्र विद्यमानो धर्मः दृश्यत्वम् इति। चाक्षुषज्ञानविषयत्वम् इति, चाक्षुषज्ञानविषयत्वं दृश्यत्वम् इति यदि उच्यते तर्हि किं भवति, पक्षैकदेशे हेतुर्न स्यात्, पक्षे अतीन्द्रियपदार्थाः अपि प्रविष्टाः। चक्षुषा दृश्यमानस्य प्रपञ्चस्यैव मिथ्यात्वं साधयितुम् अद्वैती उद्युक्तो नास्ति, किन्तु चक्षुषा यन्न दृश्यते अन्येन इन्द्रियेण दृश्यते तेषां मिथ्यात्वं नापेक्षते वा, यत् नैव प्रत्यक्षी भवति तस्यापि मिथ्यात्वं नापेक्षते वा, सर्वं अपेक्षते। ब्रह्मव्यतिरिक्तस्य प्रतीयमानस्य सर्वस्य मिथ्यात्ववादिनः अपेक्षते। तर्हि तत् साधारणः पक्षे तत्सर्वं प्रविष्टमस्ति। तत् साधारणं कश्चन साधारणो धर्मः अवश्यं भवेत्, तत्र सन्देहो नास्ति दृश्यत्वम् इत्यनेन।
तत्र दृश् धातोः ज्ञानसामान्यवाचित्वम् अस्ति वस्तुगत्या। यत्तद् अद्रेश्यम् इति श्रुतिः, अद्रेश्यम् इति ब्रह्मणि विशेषणं दीयते। ब्रह्मणः अद्रेश्यत्वम् इति विशेषणं यच्छन्ती श्रुतिः किमिच्छति? तद्भिन्नस्य दृश्यत्वम् इति, ज्ञानविषयत्वम्। एवञ्च ज्ञानविषयत्वम् अत्र सामान्यतः विवक्षितम् इति अवगन्तव्यम्। दृश्यत्वं नाम दृश् धातोः ज्ञानसामान्यवाचित्वं स्वीकृत्य दृश्यत्वम् इत्युक्ते यत्प्रत्ययः विषयत्वम् इत्यर्थे। एवञ्च ज्ञानविषयत्वं दृश्यत्वं, यत् ज्ञायते तद् मिथ्या इति उक्तं भवति। तर्हि अनेके प्रश्नाः स्वभावतः भवन्त्येव। तत्र विकल्पाः कृताः। तथा हि किमिदं दृश्यत्वं वृत्तिव्याप्यत्वं वा इति। तत्र ज्ञानविषयत्वम् इत्युक्तं खलु। वेदान्तप्रक्रियानुसारेण ज्ञानम् इति शब्दस्य ज्ञानं नाम किं? ज्ञानं नाम किम् इति पृष्टे वृत्तौ ज्ञानत्वव्यवहारः अस्ति, चैतन्येऽपि ज्ञानत्वव्यवहारः अस्ति। तर्हि वृत्तिरूपज्ञानस्य विषयः इत्यर्थो वा, अथवा चैतन्यरूपस्य ज्ञानस्य विषयः इत्यर्थो वा, अथवा वृत्तिर्वा चैतन्यं वा इत्यादि विशेषान् विना सामान्यतः ज्ञानस्य विषयः इति एवमेव ज्ञानविषयत्वम् इत्यर्थो वा इत्येतत् सर्वं परीक्षणीयं। तदर्थं विकल्पः क्रियते। तथा हि दृश्यत्वं वृत्तिव्याप्यत्वं वा। अत्र व्याप्यत्वं नाम व्यापकत्वं व्याप्यत्वम् इति सः अर्थो न। व्याप्यत्वं नाम विषयत्वम् इत्यर्थः। एवञ्च वृत्तिविषयत्वम् इति प्रथमो विकल्पः। व्यापकतानिरूपितव्याप्यता इत्यर्थो न। वृत्तिव्याप्यत्वं वृत्तिविषयत्वम् अथवा फलव्याप्यत्वं वा इत्यस्ति। फलम् इति शब्देन किमुच्यते वेदान्तशास्त्रे? फलं, फलं नाम मोक्षः फलं तन्न। ज्ञानप्रसङ्गे फलम् इत्युच्यते। फलं नाम भग्नावरणचैतन्यं फलम् इत्युच्यते। वृत्तिः विषयदेशं गत्वा अज्ञानावरणं निवर्तयति, चैतन्ये विद्यमानम् अज्ञानावरणं निवर्तयति। यदा अज्ञानावरणं निवर्तते तदा तत् चैतन्यं वृत्तौ प्रतिफलति इत्यादि प्रत्यक्षप्रक्रिया प्रसिद्धा अस्ति। एवञ्च वृत्तिप्रतिफलितं निवृत्तावरणं यत् चैतन्यं तत् फलम् इति शब्देन उच्यते। एवञ्च फलव्याप्यत्वं वा, प्रमाणजन्यवृत्तिप्रतिफलितचैतन्यं फलं। किमर्थं तत् फलम् इति शब्देन उच्यते इत्युक्ते वृत्तिनिर्गमस्य फलं खलु तत्। अतः वृत्तिः किमर्थं निर्गता इत्युक्ते अज्ञाननिवृत्त्यर्थम्। एवञ्च अज्ञाननिवृत्तिपूर्वकं चैतन्यस्य प्रतिफलनं जायते इत्येव तस्य फलं। विषयदेशे वृत्तौ चैतन्यप्रतिफलनं जायते, तस्मात् प्रतिफलितं तत् चैतन्यं वृत्तिनिर्गमस्य फलम् इति कृत्वा फलम् इति शब्देन उच्यते। अतः फलव्याप्यत्वं फलीभूतचैतन्यविषयत्वम् इत्यर्थः। फलीभूतं यत् फलशब्देन उच्यमानं चैतन्यात्मकं यज्ञानं, चिद्रूपं यज्ञानं तद्विषयत्वं दृश्यत्वम् इत्यर्थः। साधारणं वा इत्युक्ते उभयसाधारणम्। उभयसाधारणः एको धर्मो नास्ति। अतः किं वक्तव्यम्? अन्यतरत्वम् इत्येव। वृत्तिव्याप्यत्व फलव्याप्यत्वयोरन्यतरवत्वम् इत्येव उक्तम्। वृत्तिव्याप्यत्व फलव्याप्यत्वयोरन्यतरवत्वम् इत्यर्थः। उभयसाधारणम् इत्युक्ते। अनन्तरं कदाचित् कथञ्चित् चिद्विषयत्वं वा इति दृश्यत्वं। चिद्विषयत्वमेव पूर्वं फलव्याप्यत्वम् इत्युक्तेपि फलशब्देनापि चैतन्यमेव उच्यते। चिद्विषयत्वमेव, परन्तु फलत्वेन रूपेण निवेशनं कृतं, चित्त्वेन रूपेण न। फलत्वेन भग्नावरणचैतन्यत्वेन रूपेण निवेशनं कृत्वा फलव्याप्यत्वम् इति कोटिः कल्पिता अस्ति। इदानीं तदपेक्षया भेदः अपेक्षते खलु। अतः चिद्विषयत्वम् इति कोटिः। कदाचित् कथञ्चित् इत्येतत् सर्वं विवरणं तावदेव। चिद्विषयत्वम् इत्येव कल्पः, चतुर्थः कल्पः। कदाचित् कथञ्चित् चिद्विषयत्वम् इति। कदाचित् कथञ्चित् किमर्थं योजितम् इति अनन्तरं स्पष्टीभवति। अनन्तरं पञ्चमो विकल्पः
स्वव्यवहारे स्वातिरिक्त संविदपेक्षा नियतिः स्वव्यवहारे स्वातिरिक्त संविदपेक्षा नियतिः दृश्यत्वम् घटादिषु इदं दृश्यत्वं भवति घटादीनां व्यवहाराय घटापेक्षया अतिरिक्ता काचन संवित् संवित् नाम ज्ञानं घट एव ज्ञानरूपो न घटः व्यवहर्तव्यश्चेत् घटापेक्षया अतिरिक्तः ज्ञानरूपः कश्चन पदार्थः तेन अपेक्ष्यते अतः स्वव्यवहारे घटादिव्यवहारे स्वातिरिक्त संविदपेक्षा नियमेन वर्तते संविदपेक्षा नियतिः इत्यस्ति इदमेव दृश्यत्वं नियतत्वम् इति अस्वप्रकाशत्वं वा इति अस्वप्रकाशत्वं दृश्यत्वम् अस्वप्रकाशत्वं ब्रह्मभिन्ने वर्तते आत्मभिन्ने सर्वत्र वर्तते आत्मैव स्वप्रकाशः एकः आत्मा च ब्रह्म च एकमेव इति कृत्वा तत्र क्लेशो मास्तु अन्यत्र सर्वत्र अस्वप्रकाशत्वम् अस्ति स्वयं प्रकाशरूपं न इत्यर्थः एवञ्च दृश्यम् इत्यस्य कोऽर्थः प्रकाशज्ञानरूपं न इत्यर्थः अस्वप्रकाशम् इत्यर्थः पश्यन्तु एकैकं कल्पं पुनः पश्यामः वृत्तिविषयत्वं दृश्यत्वम् इत्युक्ते घटादौ अस्ति वा इति परीक्षणीयं तावदेव वृत्तिविषयत्वं घटे अस्ति वा अस्ति यदा घटं पश्यामः तदा चक्षुरादिद्वारा अन्तःकरणस्य वृत्तिः घटदेशं गत्वा घटाकारेण परिणमते तादृशवृत्तिनिरूपिता आकाराख्यविषयता घटे अस्ति तस्मात् वृत्तिविषयत्वं घटे अस्ति घटादौ पक्षीभूते घटादौ वृत्तिविषयत्वरूपं दृश्यत्वम् अस्ति फलव्याप्यत्वम् इति पक्षे तदपि घटे अस्ति वा अस्ति फलं नाम तादृशवृत्तिप्रतिफलितचैतन्यं तादृशचैतन्यविषयत्वं घटे अस्ति इत्युक्ते चैतन्यनिरूपितं विषयत्वं नाम चैतन्ये तादात्म्येन अध्यस्तत्वं प्रमात्रभिन्नत्वम् इत्युच्यते खलु प्रमात्रचैतन्ये अध्यस्तत्वम् इदमेव फलव्याप्यत्वम् इत्यनेन तद् घटे अस्ति भग्नावरणचैतन्ये यो विषयः अध्यस्तः स विषयः तेन चैतन्येन प्रकाश्यते इति अस्माकं प्रक्रिया तां प्रक्रियां ज्ञात्वा एव सः विकल्पं स्थापयति फलव्याप्यत्वं वा उभयसाधारणं वा उभयसाधारणं नाम मया उक्तं खलु वृत्तिव्याप्यत्व फलव्याप्यत्वयोः अन्यतरवत्वम् एतद्वा तद्वा इति तदपि भवति कदाचित् कथञ्चित् चिद्विषयत्वं तदप्यस्ति घटे अवश्यमस्ति कदाचित् कथञ्चित् अवश्यं सः चिद्विषयो भवति स्वव्यवहारे स्वातिरिक्त संविदपेक्षा नियतिः तदस्ति इति पूर्वमेव उक्तम् अस्वप्रकाशत्वं घटे अस्ति सर्वमस्ति एवञ्च एतेषु विकल्पेषु किं भवता स्वीक्रियते इति सः पृच्छति समयः वर्तते खलु अस्ति किञ्चिदस्ति पूर्वपक्षं समापयामः अत्र इदानीम् एकैकं खण्डयति न आद्यः वृत्तिविषयत्वं दृश्यत्वम् इति उच्यते चेत् आत्मनि व्यभिचारः इदानीं हेतुविचारः अस्माभिरारब्धः अस्ति तर्हि व्यभिचारदोषः वक्तव्यः अतिव्याप्तिः अव्याप्तिः इति न साध्याभाववति हेतोः वृत्तित्वे व्यभिचारः साध्यं भवति मिथ्यात्वं मिथ्यात्वरूपसाध्याभाववति आत्मनि वेदान्तजन्यवृत्तिविषयत्वमस्ति आत्मानं प्रतिपादयन्ति वेदान्ताः तर्हि मिथ्यात्वरूपसाध्याभाववति आत्मनि वेदान्तजन्यवृत्तिविषयत्वमस्ति इति कृत्वा आत्मनि व्यभिचारो भवति ब्रह्मणि व्यभिचारो भवति इत्यर्थः अत एव न तृतीयोऽपि इति इत्युक्ते तृतीयम् उभयसाधारणम् इत्युक्तं खलु प्रथमस्य कल्पस्य व्यभिचारो वर्तते चेत् उभयसाधारणम् इति पक्षस्यापि व्यभिचारस्तु उक्त एव तस्मात् अत एव तृतीयोऽपि नापि द्वितीयः अस्तु द्वितीयं पक्षं स्वीकुर्मः इत्युक्ते द्वितीयं द्वितीयः पक्षो भवति फलव्याप्यत्वम् इति फलव्याप्यत्वम् आत्मनि नास्ति यतोहि फलं नाम भग्नावरण चैतन्यं
फलव्याप्यत्वं नाम भग्नावरण चैतन्य विषयत्वं तच्च विषयत्वं तादात्म्येन तादृश चैतन्ये अध्यस्तत्वरूपम् इति मया पूर्वमेव उक्तं। तर्हि आत्मनि चैतन्ये अध्यस्तत्वम् आत्मनि अस्ति वा, आत्मैव स्वयं चैतन्यरूपम् इति कृत्वा फलव्याप्यत्वं दृश्यत्वम् इति यदा उच्यते तदा आत्मनि व्यभिचारो वारयितुं शक्यते। तर्हि तदैव अस्तु इत्युक्ते नापि द्वितीयः नित्यातीन्द्रिये शुक्तिरूप्यादौ च तदभावेन भागासिद्धिसाधनवैकल्ययोः प्रसङ्गात्। नित्यातीन्द्रिये, नित्यातीन्द्रियं नाम किं? नियमेन अतीन्द्रियपदार्थः, धर्माधर्मादिकं गुरुत्वादिकम् इति तर्कशास्त्रे प्रसिद्धं। तेषु पदार्थेषु भग्नावरणचैतन्यविषयत्वं नास्ति। कुतः? भग्नावरणचैतन्यं कदा भवति इति चेत् प्रत्यक्षवृत्त्या एव तत्र विषयावच्छेदेन आवरणभङ्गो भवति। अन्यथा विषयावच्छेदेन आवरणभङ्गो चैतन्यावरणभङ्गो न भवति। अतीन्द्रियपदार्थेषु भग्नावरणचैतन्यसम्बन्धो नास्ति। अतः नित्यातीन्द्रियेषु अयं हेतुः न भवति। नित्यातीन्द्रियपदार्थाः अपि अनेके पक्षे प्रविष्टाः, तत्र मिथ्यात्वम् अपेक्षते, मिथ्यात्वं साधनीयं। पक्षैकदेशे नित्यातीन्द्रियपदार्थे हेतुः न स्यात् इति को दोषः? भागासिद्धिः। अनन्तरं दृष्टान्तीकृते शुक्तिरूप्येपि न स्यात् इति कृत्वा साधनवैकल्यं, दृष्टान्ते हेत्वभावः साधनवैकल्यं। दृष्टान्तीकृते शुक्तिरूप्ये किं भवति? भग्नावरणचैतन्यविषयत्वं न भवति। यतोहि शुक्तिरूप्यस्य अज्ञान आवरणमेव नास्ति। शुक्तिरूप्यं न अज्ञानेन आवृतम्। अज्ञानेन कस्य आवरणं भवति इत्युक्ते विद्यते परन्तु न प्रकाशते इति स्थितिम् उपवर्णयितुमेव अज्ञानेन आवरणं कल्प्यते। शुक्तिरूप्यं यदा उत्पद्यते तदा प्रभृति प्रकाशते, यदा न प्रकाशते तदा तत् नष्टं भवति। तस्मात् विद्यते परन्तु न प्रकाशते इति स्थितिः शुक्तिरूप्यस्य न भवति। ज्ञातैकसत्ताकत्वात्, ज्ञातैकसत्ताकम् इत्युच्यते। तर्हि इत्युक्ते विद्यमानता दशायाम् अवश्यं ज्ञायते इति स्थितिरस्ति। अतः शुक्तिरूप्ये अज्ञान आवरणमेव न कल्प्यते। अज्ञानेन उत्पद्यमानत्वं भवतु, शुक्तिरूप्यम् अज्ञानेन उत्पद्यते परन्तु अज्ञानेन आव्रियते इति तु नास्ति। तर्हि शुक्तिरूप्यप्रकाशकं यत् चैतन्यं, साक्षिचैतन्यं, तत् भग्नावरणकचैतन्यं नास्ति, यतः तत्र आवरणमेव नास्ति इति कृत्वा शुक्तिरूप्यप्रकाशकस्य चैतन्यस्य फलम् इति व्यवहारो नास्ति। तस्मात् फलव्याप्यत्वं, फलीभूतचैतन्यविषयत्वरूपं फलव्याप्यत्वं शुक्तिरूप्यादौ नास्ति। अतः साधनवैकल्यम् इति दोषो भवति। अतः फलव्याप्यत्वम् इति पक्षे दोषद्वयं, भागासिद्धिः साधनवैकल्यं च। नापि चतुर्थः, चतुर्थपक्षकः कदाचित् कथञ्चित् चिद्विषयत्वम् इति। इदं व्यभिचारं वक्तुमेव तथा लिखितमस्ति, कदाचित् कथञ्चित् चिद्विषयत्वम् इति। नापि चतुर्थः ब्रह्मणि व्यभिचारः इत्येव। ब्रह्मणि व्यभिचारः कथं? ब्रह्म पूर्वं न ज्ञातम्, इदानीं वेदान्तेन ज्ञातम् इत्यनुभवेन तत्र व्यभिचारो भवति। ब्रह्म बहुकालपर्यन्तं मया न ज्ञातम्, इदानीं वेदान्तं पठित्वा ब्रह्मस्वरूपं ज्ञातम् उच्यते खलु। तर्हि कदाचित् ज्ञातं, कथञ्चित् ज्ञातं। कदाचित् ज्ञातम् इत्युक्ते सर्वदा पूर्वं न ज्ञातम्, इदानीं ज्ञातम्, अतः कदाचित् ज्ञातम्। कथञ्चित् ज्ञातम् इत्यस्य कोऽर्थः? अन्येन प्रमाणेन न ज्ञातं परन्तु वेदान्तवाक्येन ज्ञातम्। अन्येन प्रमाणेन न ज्ञातं यद्यपि तथापि वेदान्तवाक्येन ज्ञातम् इत्येवं कदाचित् कथञ्चित् चिद्विषयत्वं, चित् नाम ज्ञानं, चिद्विषयत्वं ब्रह्मणि अस्ति अथवा आत्मनि अस्ति इति कृत्वा तत्र व्यभिचारः, मिथ्यात्वाभाववति आत्मनि कदाचित् कथञ्चित् चिद्विषयत्वरूपहेतोः सत्वात् व्यभिचारः। नापि पंचमः, पंचमपक्षकः स्वव्यवहारे स्वातिरिक्त संविदपेक्षा नियतिः इति। तदपि खण्डयति, तथा न। नापि पंचमः
ब्रह्मणि अपि अद्वितीयत्वादि विशिष्ट व्यवहारे संविदन्तरापेक्षा नियतिदर्शनेन व्यभिचारात् इति। पश्यतु, ब्रह्मणि ब्रह्मणः व्यवहाराय संविदन्तरं नापेक्षते। अन्यस्य सर्वस्यापि व्यवहाराय घटपटादीनां व्यवहाराय स्वातिरिक्तसंविदपेक्षा अस्ति। ब्रह्मणस्तु तथा नास्ति। किमर्थं नास्ति? स्वप्रकाशत्वात् इति मत्वा अद्वैती एवं हेतुं स्थापितवान् इति। परन्तु एवं न वक्तुं शक्यते। स्वप्रकाशस्वरूपं यदस्ति तस्य स्वप्रकाशत्वादेव संविदन्तरं स्वरूपव्यवहारे नापेक्षते। परन्तु किञ्चित् विशिष्टरूपेण ब्रह्मणो व्यवहाराय संविदन्तरम् अपेक्षते इति। वृत्तिः, वृत्तिप्रतिफलितचैतन्यं सर्वम् अपेक्षते। विशिष्टरूपेण व्यवहारो नाम अद्वितीयत्वादि विशिष्टव्यवहारः। ब्रह्म अद्वितीयं, ब्रह्म जगत्कारणम्, एवं रूपेण किञ्चित् विशिष्टरूपेण ब्रह्मणो व्यवहारः। तादृशव्यवहाराय प्रमाणजन्या वृत्तिः अपेक्षते खलु। वृत्तिरपि एका संवित्, वृत्तिः ज्ञानं भवति। एवञ्च वृत्तिम् अपेक्षैव अयं व्यवहारो भवति। भवता इदम् अवगन्तव्यं, वृत्तिरपि इदानीं संवित् इति स्वीकृत्य स्वातिरिक्तसंवित् इत्यनेन वृत्तिः ग्राह्या, अथवा वृत्तिप्रतिफलितचैतन्यम् इति वा भवतु, तदपि वृत्तिविशिष्टरूपेण किञ्चित् पृथक् स्वापेक्षया अतिरिक्तम् इति मत्वा प्रश्नः कर्तव्यः। स्वातिरिक्तसंविदपेक्षा अस्ति। प्रमाणजन्यवृत्तिम् अपेक्षैव इदानीं पश्यतु, ब्रह्म जगत्कारणम् इति भवता व्यवहर्तव्यं। जगत्कारणत्वविशिष्टरूपेण ब्रह्मणो व्यवहारः कर्तव्यश्चेत् ब्रह्मणो जगत्कारणत्वग्राहकं प्रमाणम् अपेक्षते। यतो वा इमानि भूतानि जायन्ते इत्यादि वाक्यं स्वीकृत्य तादृशवाक्यप्रमाणजन्यां वृत्तिमादाय ब्रह्म जगत्कारणम् इति मया व्यवहारः क्रियते। एवञ्च ब्रह्मणोऽपि ब्रह्मणि अद्वितीयत्वादि विशिष्टव्यवहारे संविदन्तरापेक्षा नियतिदर्शनेन, संविदन्तरापेक्षा नियमेन दृश्यते इति कृत्वा व्यभिचारात् नापि षष्ठः अस्वप्रकाशत्वम् इति षष्ठः कल्पः। ब्रह्म स्वप्रकाशम्, अन्यत् सर्वम् अस्वप्रकाशम्। तर्हि सौकर्यमस्ति। अस्वप्रकाशत्वं दृश्यत्वम् इत्युक्ते ब्रह्मणि व्यभिचारो नास्ति इति चेत् न। किम् अस्वप्रकाशत्वं नाम इति प्रष्टव्यं। स्वप्रकाशत्वाभावः अस्वप्रकाशत्वम् अस्तु। तर्हि किं नाम स्वप्रकाशत्वं? स्वप्रकाशत्वं नाम किम्? आत्मा स्वप्रकाशः इत्युच्यते। किं नाम स्वप्रकाशत्वम् इत्यस्य लक्षणं वक्तव्यम्। स हि अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वाभावरूपः। किं स्वप्रकाशत्वं न अस्वप्रकाशत्वम्। अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वं, तदभावः अस्वप्रकाशत्वम् इति वक्तव्यम्। अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वं, तदभावः अस्वप्रकाशत्वम् इति वक्तव्यम्। तत्र स्वप्रकाशत्वलक्षणस्य किञ्चित् स्वरूपम् इदानीम् एतत् प्रसङ्गात् अवगन्तव्यम्। अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वम् इत्युक्तम्। ब्रह्मण्येव भवति इदं। ब्रह्मणि अथवा आत्मनि इति। आत्मा स्वप्रकाशः, ब्रह्म स्वप्रकाशम् इति वर्तते। स्वयमेव तदेव स्वयं ज्ञानरूपम् इति खलु आशयः। इत्युक्ते अवेद्यत्वम् अस्ति तत्र। अवेद्यत्वम् इत्युक्ते भग्नावरणचैतन्य अविषयत्वं। वेद्यत्वं नाम केवलं ज्ञानविषयत्वम् इत्यर्थो न। वेद्यत्वं ज्ञानविषयत्वम्, अवेद्यत्वं ज्ञानाविषयत्वम् इत्यर्थो न। भग्नावरणचैतन्य अविषयत्वं फलम् इत्युक्तं खलु। भग्नावरणचैतन्य अविषयत्वम् अवेद्यत्वम्। अनन्तरम् अपरोक्षव्यवहारयोग्यत्वम्, अपरोक्षव्यवहारयोग्यत्वं स्पष्टमस्ति। आत्मा अपरोक्षतया व्यवह्रियते। आत्मा अपरोक्षतया व्यवह्रियते खलु। अपरोक्षत्वम् अस्ति आत्मनि। अपरोक्षव्यवहारयोग्यत्वम् अस्ति, अवेद्यत्वं च अस्ति। भग्नावरणचैतन्यविषयत्वं तत्र नास्ति, तत्पूर्वमेव उक्तम्। एवं रीत्या तत्र ब्रह्मणि अथवा आत्मनि
स्वप्रकाशत्वलक्षणस्य समन्वयः कर्तव्यः। अत्र दलद्वयं किमर्थम् इति विचारणीयम्। अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वम् इत्युक्ते घटादौ अतिव्याप्तिः, घटादौ अतिव्याप्तिः, घटादौ घटः अपरोक्षः इत्येवं व्यवहारविषयत्वयोग्यत्वमस्ति घटे। तस्मात् अवेद्यत्वम् इति दलं निविष्टम्। अन्यथा अस्वप्रकाशे घटादौ स्वप्रकाशत्वलक्षणस्य अतिव्याप्तिः स्यात्, अतः अवेद्यत्वम् इति दलं निवेशितम्। घटादौ च अवेद्यत्वं नास्ति, किन्तु वेद्यत्वमेव वर्तते, भग्नावरणचिद्विषयत्वमेव वर्तते, न तु तदविषयत्वम्। वेद्यत्वं नाम भग्नावरणचिद्विषयत्वं वेद्यत्वम्। घटे घटाकारवृत्तौ प्रतिबिम्बितभग्नावरणचिद्विषयत्वं घटे अस्ति, तस्माद् वेद्यत्वमेव वर्तते, न तु अवेद्यत्वम् इति घटे नातिव्याप्तिः, घटादौ नातिव्याप्तिः स्वप्रकाशत्वलक्षणस्य। अस्तु, तर्हि अवेद्यत्वमात्रम् उच्यताम् इत्युक्ते अवेद्यत्वं शुक्तिरूप्येऽप्यस्ति। अवेद्यत्वं शुक्तिरूप्येऽप्यस्ति इति। अवेद्यत्वं पूर्वोक्तरीत्या भग्नावरणचित् अविषयत्वं, शुक्तिरूप्यप्रकाशकं यत् चैतन्यं तद् भग्नावरणकचैतन्यं नास्ति, कुतः शुक्तिरूप्ये आवरणं नास्ति। पुनः पुनः न वक्तव्यं, मया एकवारम् उक्तमेव। एवञ्च भग्नावरणकचिदविषयत्वरूपम् अवेद्यत्वं शुक्तिरूप्ये अस्ति इति कृत्वा, न केवलं शुक्तिरूप्ये सुखादावप्यस्ति इति कृत्वा तत्र सर्वत्र सुखदुःखादौ तत्रापि अस्ति, आवरणं नाङ्गीक्रियते। रागद्वेषादौ सर्वत्र आवरणं नाङ्गीक्रियते। एवञ्च सर्वत्र अवेद्यत्वरूपधर्मो वर्तते इति कृत्वा तेषामपि स्वप्रकाशत्वापत्तिः, तद्वारणाय अपरोक्षव्यवहारविषयत्वम् इति वक्तव्यम्। किम् एतेन कथं दोषवारणम्? इत्येषाम् अपरोक्षव्यवहारविषयत्वं नास्ति वा? शुक्तिरूप्यं यदा दृश्यते तदा शुक्तिरूप्यं पश्यामि, शुक्तिरूप्यम् अपरोक्षम् इत्येव खलु व्यवह्रियते, सुखम् अपरोक्षम् इति व्यवह्रियते। तर्हि एतेषु सर्वेषु अपरोक्षव्यवहारयोग्यत्वमस्ति। कथं तर्हि अपरोक्षव्यवहारयोग्यत्वम् इति दलदानेन कथम् अतिव्याप्तिवारणम् इति चेत् तद्दलम् इतोपि किञ्चित् परिष्कर्तव्यम्। अपरोक्षव्यवहारयोग्यत्वं नाम अविद्यानिवर्तकवृत्तिविषयत्वम् इति किमपि परिष्क्रियते। अत्रैव आगच्छति इति चिन्तयामि। अविद्यानिवर्तकवृत्तिविषयत्वं, प्रमाणजन्यवृत्तिविषयत्वम् इति आशयः। प्रमाणजन्यवृत्तिविषयत्वं शुक्तिरूप्यादौ नास्ति। अपरोक्षव्यवहारः इत्युक्ते केवलं यथाश्रुतार्थो न, प्रमाणजन्य अविद्यानिवर्तकवृत्तिविषयत्वम् इत्यर्थः। शुक्तिरूप्यादौ वा सुखादौ वा प्रमाणजन्या वृत्तिर्नास्ति। सुखादौ प्रमाणं नास्ति, स्वकीयं सुखमुच्यते। स्वकीये सुखे प्रमाणं न व्याप्रियते, यतः स्वकीयं सुखं मनसा गृह्यते, मनसस्तु इन्द्रियत्वं नाङ्गीकृतम् इति कृत्वा प्रमाणजन्या वृत्तिर्नास्ति सा। सुखे मम तत्र प्रमाणजिज्ञासा अपि नास्ति। पश्यतु, किम् अहं सुखी इत्यत्र किं प्रमाणम् इति काचन जिज्ञासा अस्ति वा? नैव भवति। सुखी यदा भवति सुखी भवाम्येव, मम सुखवत्वे किं प्रमाणम् इति एका जिज्ञासा अपि नास्ति, प्रमाणस्य अवतारोपि नास्ति। एवञ्च अविद्यानिवर्तकवृत्तिविषयत्वम् अपरोक्षव्यवहारयोग्यत्वम् इति परिष्कर्तव्यम्। एवं रीत्या अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वं तदभावः अस्वप्रकाशत्वम् इति वक्तव्यम्। तर्हि किं भवति? तथा च शुक्तिरूप्यादेरपि अपरोक्षव्यवहारयोग्यत्वेन साधनवैकल्यादिति चेत् मैवम् इति। अत्र मया वस्तुगत्या किं कृतम्? एकम् अबद्धं कृतम्। अस्ति अपरोक्षव्यवहारयोग्यत्वम् इत्यस्य परिष्कृतार्थः उक्तः। एतद् उक्तं चेत् इदानीं दोषः आपादयितुं न शक्यते। किं वक्तव्यमस्ति इदानीं? अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वम् इति यथाश्रुतं स्वीकृत्य दोषः आपादनीयः। अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वरूपं स्वप्रकाशत्वं कुत्र अस्ति? शुक्तिरूप्ये अस्ति। मया किं कृतं? मया किम् अबद्धं कृतम् इत्युक्ते, शुक्तिरूप्ये यथा दोषवारणं भवति तथा तस्य परिष्कारः उक्तः। सः परिष्कारः इदानीं न वक्तव्यः। इदानीम् उक्तं चेत् तस्य किं पूर्वपक्षिणां पङ्क्तिः योजयितुं न शक्यते। पूर्वपक्षी किं करोति इत्युक्ते,
इदं परिष्कारं परिष्कृतरूपं मनसि अनिधाय अथवा अज्ञात्वा यथाश्रुतं स्वीकृत्य योजयति। कथम् इत्युक्ते अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वं तदभावः स्वप्रकाशत्वम् इति खलु उक्तं। तर्हि पश्यन्तु, अवेद्यत्वम् अपि अस्ति शुक्तिरूप्ये, अपरोक्षव्यवहारयोग्यत्वं च अस्ति इति कृत्वा शुक्तिरूप्यादौ स्वप्रकाशत्वलक्षणमेव समन्वितं, न तु अस्वप्रकाशत्वरूपं दृश्यत्वम्। दृश्यत्वरूपो हेतुः दृष्टान्तीकृते शुक्तिरूप्ये अस्ति इति वक्तव्यं खलु युष्माभिः। इदानीं दृश्यत्वं नाम किम्? अस्वप्रकाशत्वम् इत्युक्तम्। शुक्तिरूप्ये इदानीं स्वप्रकाशत्वम् अस्ति वा अस्वप्रकाशत्वम् अस्ति वा? स्वप्रकाशत्वमेव अस्ति। तत् कथम्? अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वं स्वप्रकाशत्वम् इति भवता एव लक्षणं कृतमस्ति। इदं च शुक्तिरूप्य साधारणं। शुक्तिरूप्ये अवेद्यत्वमस्ति, अपरोक्षव्यवहारयोग्यत्वं च अस्ति इति कृत्वा शुक्तिरूप्ये स्वप्रकाशत्वमेव आगतं, न तु अस्वप्रकाशत्वम् इति कृत्वा दृष्टान्तीकृते शुक्तिरूप्ये हेतुर्नास्ति, अतः साधनवैकल्यम्। तदेव उच्यते स हि अवेद्यत्वे सति अपरोक्षव्यवहारयोग्यत्वाभावरूपः तथा च शुक्तिरूप्यादेरपि अपरोक्षव्यवहारयोग्यत्वेन साधनवैकल्यात् इति चेत् मैवम् इति इतः परं खण्डनमारभ्यते। श्वः पश्यामः। श्वः इत्युक्ते श्वः अस्ति खलु? अस्ति, श्वः अस्ति, परश्वः नास्ति। अस्तु, अद्य एतावता उपरम्यते। श्रीगुरुभ्यो नमः। ओम तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।